कविहृदयम्। श्रेयः प्राप्त्यै सरलोपायः। श्रुतिर्विभिन्ना स्मृतयश्च भिन्नाः, नैको ऋषिर्यस्य वचः प्रमाणम्। धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतः स पन्थाः। लोके व्यवहारार्थं श्रुतिः प्रमाणभूता, किन्तु श्रुतिवाक्येषु एव न ऐकमत्यम्। एकं वाक्यम् एकं तत्त्वं वदति चेत् अपरं वाक्यम् अन्यदेव वदति। सामान्याः जनाः अनयोः सामञ्जस्यं कथं वा जानीयुः? श्रुतेः अर्थं प्रतिपादयन्त्यः स्मृतयः अपि वस्तुतः प्रमाणभूताः एव, किन्तु अत्रापि सा एव कथा। विभिन्नाः स्मृतयः, एकैकस्य स्मृतिकारस्य एकैकः अभिप्रायः, अतः अत्रापि सामान्याः सम्भ्रान्ताः भवन्ति। धर्मानुगुणं व्यवहारः भवेत् इति तु स्वतः सिद्धम्, किन्तु सूक्ष्मं धर्मतत्त्वं ज्ञातुं कः मार्गः? श्रुतिस्मृत्यादयः अत्र न उपकुर्वन्ति। एवं तर्हि सामान्याः किं वा कुर्युः? ये श्रुतिं न श्रुतवन्तः, स्मृतिं न पठितवन्तः, तेषां का वा गतिः? अतः कवि वदति, श्रुतिस्मृत्यादीनां विचारं त्यजतु, महात्मनां मार्गम् अनुसरतु, तावता पर्याप्तम् इति। महात्मानः विवेकशीलाः, ते युक्तायुक्ततां साधकबाधकतां च सम्यक् विचार्य अग्रे गच्छन्ति। अतः तैः अनुसृतं मार्गं निश्चयेन अनुसर्तुं शक्नुमः वयम्। एषः एव श्रेयः प्राप्त्यै सुलभः सरलः च उपायः।